नमस्सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अद्य दशमः पाठः। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः तृतीयः इत्यत्र पञ्चप्रकरणानि वर्तन्ते। तत्र विद्यमानं प्रथमं प्रकरणं सुबन्तचिन्तनम् इत्यस्य अध्ययनं पूर्वस्मिन् पाठे समाप्तम्। अद्य अग्रे सरामः। द्वितीयं प्रकरणं विभक्तिचिन्तनम् इत्यस्य अध्ययनम् अद्य प्रारभामहे। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 41-अधिक-200तमः पाठः सर्वनामसंज्ञकशब्दानां विभक्तिरूपाणि अन्येषां शब्दानां विभक्तिरूपाणाम् अपेक्षया कुत्र भिद्यन्ते इत्यस्मिन् विषये किञ्चित् विवृणोति। सरलः विषयः। व्याकरणं प्रारम्भिकस्तरीयं यैः अधीतं तैः इदं सर्वं ज्ञायते। अत्र विशेषरूपेण सूत्राणां किञ्चित् निर्देशः अस्ति। केषाञ्चन विशिष्टानां सर्वनामसंज्ञकशब्दानां च चिन्तनं कृतमस्ति। पश्यामः। तत्र सर्वादीनि सर्वनामानि इति सर्वनामसंज्ञाविधायकं सूत्रं. So if you go to the website, in the सर्वादीनि सर्वनामानि एतेषां सर्वेषाम् आवली अत्र निर्दिष्टा वर्तते. So सर्व विश्व उभ उभय यतर ततर कतर आहत्य 41 शब्दाः तत्र सन्ति. एतेषां सर्वेषां सर्वनाम इति संज्ञा दीयते. एतेषां कानिचन रूपाणि सामान्यशब्दानाम् अपेक्षया भिद्यन्ते. सर्वः सर्वौ सर्वे इति भवति. प्रथमा बहुवचने पुल्लिङ्गे जसः शी इति सूत्रेण शी भावः. So most of you are aware of all these things. चतुर्थी एकवचने सर्वस्मै इति भवति. तत्र सर्वनाम्नः स्मै इत्यनेन ङे प्रत्ययस्य स्मै इति आदेशः भवति. एवमेव ङसिञ्योः स्मात्स्मिनौ इत्यनेन पंचमी एकवचने स्मात् इति आदेशः, सप्तमी एकवचने स्मिन् इति आदेशः. अतः सर्वस्मात् सर्वस्मिन् इति रूपं भवति. षष्ठी बहुवचनस्य आम् प्रत्ययस्य विषये आमी सर्वनाम्नः सुट् इति सुडागमे कृते सर्वेषाम् इति रूपं भवति. स्त्रीलिङ्गे चतुर्थी पंचमी षष्ठी सप्तमी इत्यत्र सर्वत्र सर्वनाम्नः स्यात् ह्रस्वश्च इत्यनेन स्यात् इति आगमः, ह्रस्वादेशः इति सर्वं कृत्वा सर्वस्यै सर्वस्याः सर्वस्याः सर्वस्याम् इति रूपाणि भवन्ति. षष्ठी बहुवचने आमी सर्वनाम्नः सुट् इत्यनेन सर्वासाम् इति रूपम् अपि भवति. अनेन प्रकारेण केषुचन स्थलेषु एतानि रूपाणि भिद्यन्ते. तत्र केषाञ्चन शब्दानां विषये कश्चन अन्यः विशेषः अपि अस्ति. तदिदानीं पश्यामः. पूर्व, पर, अवर, दक्षिण, उत्तर, अपर, अधर एते सर्वे दिशावाचकशब्दाः देशवाचकशब्दाः वा सर्वादिगणे वर्तन्ते. पूर्वपरावर्दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् अनेन गणसूत्रेण एतेषां सर्वेषां सर्वनामसंज्ञा भवति. इयं सर्वनामसंज्ञा पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् इति सूत्रेण जस् प्रत्ययस्य उपस्थितौ विकल्प्यते. अतः जस् प्रत्ययस्य विषये एतेषाम् उभयथा रूपं भवति. सर्वनामसंज्ञायां प्राप्तायां पूर्वे इति रूपं, सर्वनामसंज्ञायाः अभावे पूर्वाः इति रूपम्. अनेनैव प्रकारेण परे पराः अवरे अवराः इति सर्वत्र रूपद्वयं भवति. तदनन्तरं तस्मिन्नेव प्रकरणे विद्यमानम् एकं सूत्रं प्रथमचरमतयाल्पार्धकतिपयनेमाश्च. अनेन सूत्रेण केषाञ्चन विशिष्टानां शब्दानां पूर्वं न विद्यमाना सर्वनामसंज्ञा विधीयते.
So these words prathama, charama, taya, alpa, these are not in the sarvadigana. अतः तेषां मूलरूपेण सर्वनामसंज्ञा नास्ति. प्रथम, चरम, अल्प, अर्ध, कतिपय, तथा च तत्र तय इति अस्ति. तय इति प्रत्ययः, तस्य ग्रहणेन द्वितय, त्रितय, चतुष्टय इति सर्वेषाम् अपि ग्रहणं भवति. एते सर्वेपि शब्दाः सर्वादिगणे न वर्तन्ते, अतः मूलरूपेण सर्वनामसंज्ञकाः न सन्ति. केवलं जस् प्रत्यये परे प्रथमचरमतया अल्पार्धकतिपयनियमाश्च इति सूत्रेण तत्र विकल्पेन सर्वनामसंज्ञा विधीयते. So understand the difference. पूर्वादीनां विषये नित्यं सर्वनामसंज्ञायां प्राप्तायां जस् प्रत्यये परे तस्याः विकल्पः भवति. प्रथमादीनां शब्दानां विषये तत्र सर्वनामसंज्ञा एव नास्ति, परन्तु प्रथमचरमतया अल्पार्धकतिपयनियमाश्च इति सूत्रेण सा विकल्पेन चस् प्रत्यये परे विधीयते. अन्येषु विभक्तिप्रत्ययेषु परेषु सर्वनामसंज्ञा न भवति. अतः जस् प्रत्यये परे रूपद्वयं प्रथमे उत प्रथमाः, कतिपये उत कतिपयाः and so on. अन्येषु विभक्तिप्रत्ययेषु परेषु सर्वनाम शब्दसदृशं रूपं न भवति. अतः कतिपय इत्यस्य चतुर्थी एकवचनं कतिपयाय इति भवति, कतिपयस्मै इति न भवति. अनेनैव प्रकारेण कतिपयात् इति साधु, कतिपयस्मात् इति असाधु, कतिपयानाम् इति साधु, कतिपयेषाम् इति असाधु. So in your book, I think the title of the chapter itself is कतिपयेषाम् इति शब्दः अशुद्धः अस्ति इत्येव तत्र अस्य प्रकरणस्य शीर्षकम् अस्ति. कतिपयेषाम् इति शब्दः साधु नास्ति. षष्ठी बहुवचनस्य प्रत्यये परे कतिपय इति शब्दस्य सर्वनामसंज्ञा न भवति. कतिपय इति शब्दः सर्वादिगणे न वर्तते. केवलं प्रथमचरमतया अल्पार्धकतिपयनियमाश्च इति सूत्रेण जस् प्रत्यये परे विकल्पेन सर्वनामसंज्ञा भवति. अस्मिन्नेव सन्दर्भे सिद्धान्तकौमुद्यां प्रथमचरमतया अल्पार्ध इत्यत्र विवरणं दत्तमस्ति. एते जसः कार्यं प्रत्युक्तसंज्ञा वा स्युः. केवलं जस् प्रत्ययस्य सन्दर्भे एव इयं संज्ञा विकल्पेन विधीयते इति आशयः. बालमनोरमायां किञ्चित् विस्तरेण अत्र चर्चितम् अस्ति. तत्र पश्यामश्चेत् प्रथम, चरम, तय, अल्प, अर्ध तथा च कतिपय एते सर्वेपि शब्दाः सर्वादिगणे न सन्ति. अतः तेषां विषये सर्वनामसंज्ञा प्रारम्भे न प्राप्ता. सा इदानीं जस् प्रत्यये परे विकल्पेन विधीयते. परन्तु नेम इति अन्तिमः शब्दः सर्वादिगणे अस्ति. If you see this list of सर्वादिगण, there is name over here. अतः नेम इति शब्दस्य विषये नित्यं विद्यमाना सर्वनामसंज्ञा जस् प्रत्यये परे विकल्प्यते. So this is an example of उभय विभाषा. कुत्रचित् अप्राप्तौ विकल्पेन प्राप्तिः, कुत्रचित् प्राप्तौ विकल्पेन निषेधः. स एव विषयः तत्र बालमनोरमायां निर्दिष्टः अस्ति. तत्र नेमशब्दस्य जसि सर्वनामसंज्ञा गणे पाठात् नित्या प्राप्ता तद् विकल्पः अत्र विधीयते. नेमशब्दव्यतिरिक्तानां प्रथमादिशब्दानां गणे पाठस्य अभावात् अप्राप्ता सर्वनामसंज्ञा जसि विकल्पेन विधीयते. अतः नेमशब्दव्यतिरिक्तानां प्रथमादीनां शब्दानां जसः अन्यत्र न सर्वनामकार्यम् इति आह. शेषं रामवत्. केवलं जस् प्रत्ययस्य विषये एव तत्र कतिपये कतिपयाः, प्रथमे प्रथमाः, अल्पे अल्पाः इति रूपं भवति. अन्येषां विभक्तिप्रत्ययानां विषये तु रामशब्दवद् एव रामाय, कतिपयाय, रामाणां, कतिपयानाम् अनेन प्रकारेण रूपं सम्भवति. एतदेव सर्वम् अस्मिन् पाठे चर्चितम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानः 1,40,200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः
द्विचत्वारिंशदधिकद्विशततमः पाठः अन्तरा अन्तरे तथा च अन्तरेण इति त्रयाणां शब्दानां विषये किञ्चित् विवृणोति। तत्र एतेषां सर्वेषां शब्दानाम् अध्ययनात् पूर्वं किञ्चित् पुनरावर्तनं रीक्याप् सिंहावलोकनं कुर्मः। पूर्वं भाषापाकः तृतीयः इत्यत्र एव अन्तर अन्तर् तथा अन्त इति त्रयः शब्दाः अस्माभिः अधीताः। So we already studied three similar looking words, antar, antar and ant. इदानीम् इतोपि त्रयः शब्दाः अन्तरा अन्तरे अन्तरेण इति अस्माभिः ज्ञेयाः। तत्र किञ्चित् पुनरावर्तनं कुर्मः। अन्तर इति शब्दः बहुषु अर्थेषु 15 अर्थाः सन्ति। भेदः, छिद्रम्, आत्मीयः, मध्यः इत्येतेषु अर्थेषु प्रयुज्यते। यदन्तरं भेदः, यदन्तरं सर्षपशैलराजयोः, यदन्तरं वायसवैनतेययोः इति रामायणस्य उदाहरणम्। अन्तर् इति रेफान्तम् अव्ययम् अस्ति। मध्ये अंतर्भागे इत्यस्मिन् अर्थे प्रयुज्यते. So the reference of the corresponding lessons are also written in case you want to go back and revise. So यः अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवत्यखिलशक्तिधरस्वधाम्ना अन्याशहस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं भागवते निर्देशः वर्तते। अन्त इति अकारान्तः पुल्लिङ्गः नो चेत् नपुंसकलिङ्गशब्दः मरणं, नाशः, चरमं, सीमा, स्वरूपं, समीपम् इति भिन्नेषु अर्थेषु प्रयुज्यते। वैरस्य अन्तं गमिष्यामि इति रामायणे अवयवः अस्मिन् अर्थे अपि तस्य प्रयोगः भवति। अनेकान्ताः अत्र अवयवः इत्यस्मिन् अर्थे परिभाषेन्दुशेखरे अयं शब्दः विद्यते। मृदुलतान्तलतान्तमवलोकयत् इति शिशुपालवधे अस्ति। एतानि सर्वाणि अपि उदाहरणानि तत्र पूर्वेषु वर्गेषु अस्माभिः दृष्टानि। इदानीम् अग्रे गच्छामः। त्रयः नूतनाः शब्दाः अन्तरा, अन्तरे तथा च अन्तरेण। तत्र सर्वप्रथमम् अन्तरा तथा अन्तरे इत्येतयोः विषये चर्चां कुर्मः। On the next slide अन्तरेण इत्यस्मिन् विषये अपि वदिष्यामि। तत्र अन्तरा तथा अन्तरे इति द्वौ शब्दौ। एतयोः कः अर्थः? अमरकोशे उच्यते अन्तरे अन्तरा अन्तरेण च मध्ये स्युः। So this line of Amarakosha actually lists all these three words antara, antare and antarena. त्रयाणाम् अपि शब्दानां मध्ये इत्येव अर्थः अस्ति। अन्तरेण इति शब्दस्य विषये अनन्तरं वदामि। इदानीं केवलम् अन्तरे तथा अन्तरा इति शब्दद्वयं पश्यामः। अतः अन्तरे तथा अन्तरा इत्येतौ द्वौ अपि शब्दौ मध्ये इत्यस्मिन् अर्थे प्रयुज्येते। तत्र पूर्वं पश्यामश्चेत् अन्तर इति शब्दः अपि मध्य इत्यस्मिन् अर्थे अस्ति। अस्मात् अन्तर इति शब्दात् टाप् प्रत्यये कृते अन्तरा इति शब्दः सिद्ध्यति। So the word antara that we see over here is simply antara plus tap. मध्य इत्यस्मिन् अर्थे प्रयुक्तात् अन्तर शब्दात् टाप् प्रत्यये कृते अन्तरा इति शब्दः सिद्ध्यति। तस्य अग्रे माला शब्दसदृशानि रूपाणि सम्भवन्ति। अन्तरायाम पुरि वसति इति उदाहरणम् अन्तरं बहिर्योगोपसव्यानयोः इत्यत्र काशिकायाम् उक्तमस्ति। सो अन्तरायां पुरि नगर्याः मध्ये इन्द नगर वसति इति आशयः। अन्तरे इति यः शब्दः सः अन्तर इत्यस्य सप्तमी एकवचनं तु अवश्यमस्ति, परन्तु तस्य अत्र पृथक् रूपेण पृथक् शब्दरूपेण निर्देशः किमर्थं कृतः इति चेत्
विभक्ति प्रतिरूपकम अव्ययम इति रूपेण सह गृह्यते. What is vibhakti pratirupakam avyayam? A word that looks like a vibhakti pratyayanta word but is taken as an avyaya. So vibhakti sadrishaha vibhakti pratyayanta sadrishaha अन्यः शब्दः तस्मिन्नेव अर्थे प्रायेण प्रयुज्यते. अत्रापि अंतरे इति शब्दः विभक्ति प्रतिरूपकम् अव्ययम् इति स्वरूपेण स्वीक्रियते. तस्यापि प्रयोगस्य गणरत्नमहोदधौ विद्यमानम् उदाहरणम् आवयोः अंतरे, इन बिट्वीन् अस्, आवयोः अंतरे जाताः पर्वता सरिता द्रुमाः इति प्रयोगः कश्चन दृश्यते. अंतरा इति शब्दः यथा मया उक्तम् अंतर शब्दात् टाप् प्रत्यये कृते सिद्ध्यति, तथैव भिन्नः अव्ययसंज्ञकः अपि कश्चन अंतरा शब्दः अस्ति. हेमचन्द्रस्य एकार्थकोशे इयं पंक्तिः दृश्यते. अंतरा पुनः विनार्थे सन्निधौ मध्ये. सो अंतरा इति शब्दः भिन्नेषु अर्थेषु विना इत्यस्मिन् अर्थे, सन्निधि इत्यस्मिन् अर्थे, सन्निधि क्लोजनेस और इन विसिनिटी, मध्ये इत्यस्मिन् अर्थे, एतेषु भिन्नेषु अर्थेषु अंतरा इति शब्दः अव्ययरूपेण प्रयुक्तः दृश्यते. विना इत्यस्मिन् अर्थे न द्रक्ष्यामः पुनः जातु धार्मिकं राममन्तरा इति प्रयोगः रामायणे दृश्यते. रामम अंतरा, रामम विना, जातु एनी टाइम, पुनः धार्मिकं न द्रक्ष्यामः. सन्निधिः नो चेत् मध्ये इत्यस्मिन् अर्थे अंतरा त्वाम माम च हरिः. बिटवीन यू एंड मी इज द हरि, और क्लोज टू यू एंड मी इज द हरि इत्यस्मिन् अर्थे शिशुपालवधे अयं शब्दः प्रयुक्तः अस्ति. अत्र अंतरा त्वाम द्वितीया विभक्तिः अस्ति. अंतरा माम द्वितीया विभक्तिः अस्ति. अत्र सूत्रं पाणिनिना कृतम् अंतरा अंतरेण युक्ते. अनेन सूत्रेण अंतरा इति शब्दस्य योगे अंतरेण, the one word that we will see on the next screen, अंतरेण इति शब्दस्य अपि योगे द्वितीया विभक्तिः विधीयते. अतः त्वाम अंतरा माम अंतरा इति प्रयोगः दृश्यते. अनेन प्रकारेण अंतरे इति शब्दः विभक्ति प्रतिरूपकम् अव्ययम्, अंतरा इति शब्दः आकारान्त स्त्रीलिङ्गः कश्चन शब्दः, नो चेत् अन्यः अव्ययसंज्ञकः अपि अंतरा शब्दः. तस्य तु रूपाणि न भवन्ति, अव्ययसंज्ञकम् अस्ति, अंतरा इत्येव सर्वत्र प्रयुज्यते. अनेन प्रकारेण एतौ द्वौ शब्दौ भाषायां प्रयुक्तौ दृश्यते. अग्रे अस्ति अंतरेण इति शब्दः. अयमपि अव्ययसंज्ञकः शब्दः. पुनरेकवारं विभक्ति प्रतिरूपकाश्च निपाताः इत्यनेन तस्य अव्ययसंज्ञा भवति. Something that looks like a tritiya vibhakti but it is not a tritiya vibhakti, it is an avyaya. अंतरेण इति अव्ययसंज्ञकः शब्दः. अमरकोशे सा एव पंक्तिः अंतरे अंतरा अंतरेण च मध्ये स्युः. मध्ये इत्यस्मिन् अर्थे अयं शब्दः प्रयुज्यते. अंतरेण वै योनिं गर्भः संचरति. What a beautiful statement. गर्भः जीवः योनिम अंतरेण संचरति, moves between the yonis, from one yoni to another yoni to one more yoni. So अंतरेण वै योनिं गर्भः संचरति. शिशुपालवधे अन्यः एकः निर्देशः लभ्यते. मृणालसूत्रामलमन्तरेण स्थितश्चलच्चामरयोर्द्वयं सः. So meaning I'll just explain in 1 minute. Chamara ityukte the fan, vyajanam. So fan, the two blades of the fan have been connected. So chamarayoho dvayam antarena. In between the two blades of the fan, the connecting
component of the two blades of the fan चामरयोः द्वयम् अंतरेण. पुनरेकवारम् अत्र द्वितीया अस्ति. earlier we saw अंतरा अंतरेण युक्ते, तत्र द्वितीया दृश्यते. अतः चामरयोः द्वयम् अंतरेण. What is present connecting those two blades of the fan? मृणाल सूत्र अमलम. Amalam, a cord. Mrunal Sutra, the roots of the lotus tree. So the roots of the lotus plant, a string, a cord made from that particular entity is connecting the two blades of the fan. Mrunal Sutra malamantarena stitaschala chamarayor saha. अत्र व्याकरणरूपेण किं द्रष्टव्यं? चामरयोर्द्वयं तत्र अंतरेण, द्वयम् अंतरेण सः स्थितः इति आशयः. अयम् अंतरेण इति शब्दः यथा मध्ये इत्यस्मिन् अर्थे प्रयुज्यते, तथैव विना इत्यस्मिन् अर्थे अपि अस्य प्रयोगः दृश्यते. अंतरेण शब्दः तत् च विनार्थं च इति अंतरा अंतरेण युक्ते इत्यत्र काशिकायां स्पष्टीकृतम् अस्ति. So in antara antarena yukte, he first describes the word antara. He says antara iti shabdaha madhyam ityasmin arthe prayujyate, and then he talks about antarena. So he says antarena iti shabdaha tat cha. So whatever meaning has been told earlier what was told? Antara ityasya arthaha madhya, that was told. So antarena iti shabdaha तत् इत्युक्ते तस्मिन् अर्थे, इत्युक्ते मध्यम अस्मिन् अर्थे, तथा च विना अस्मिन् अर्थे अपि प्रयुज्यते. So this looks a very weird statement, but the context makes it very clear. अंतरेण शब्दः तत् च विनार्थं च. In two meanings it is used. मध्यम इत्यस्मिन् अर्थे, विना इत्यस्मिन् अर्थे. तत्र मध्यम इत्यस्मिन् अर्थे तु पूर्वम् अस्माभिः उदाहरणानि दृष्टानि. विना इत्यस्मिन् अर्थे कानिचन उदाहरणानि. अंतरेण हरिं न सुखम, विना हरिं न सुखम इति सिद्धान्तकौमुद्याम् उदाहरणं विद्यते. Another example of antarena, this is not written on the slide but I just now remembered. पूर्वस्मिन् वर्गे पुरुषोदरादीनि यथोपदिष्टम् इत्यस्य अध्ययन समये किं नाम शिष्टाः इति अस्माभिः किञ्चित् दृष्टम्. अस्मिन् आर्यावर्ते आर्यनिवासे ये ब्राह्मणाः कुम्भिधान्याः अलोलुपाः अगृह्यमाणकारणाः किञ्चिद् अन्तरेण कस्याश्चित् विद्यायाः पारङ्गताः तत्र भवन्तः शिष्टाः. So that किञ्चिद् अन्तरेण fragment appears over there. किञ्चिद् अन्तरेण इत्युक्ते किञ्चिद् विना, without any kind of attachment, without any kind of laukika interest. That is one interpretation, and without keeping anything for option. So kinchidapi vina tyaktva, without leaving anything. That is also another interpretation. Both the interpretations are seen. So tatrapi antarena iti shabdaha asmabhihi prayuktah drishyate. तत्र कश्चन अन्यः विषयः मुग्धबोध व्याकरणम्. किञ्चित् अन्यत् व्याकरणम् अस्ति. तस्मिन् व्याकरणे किमुक्तमस्ति? विनार्थे इत्युक्ते विना इति शब्दस्य अर्थे द्वितीया तृतीये पर्यायेण. विना इति शब्दस्य अर्थे यः कोऽपि शब्दः प्रयुज्यते तत्र द्वितीया नो चेत् तृतीया विभक्तिः अपि भवितुम् अर्हति. So श्रीर्नेशेन विना शंभुना अंतरेण अच्युतम. So अच्युतम अंतरेण, शंभुना अंतरेण. So you have a dvitiya in one place, you have a tritiya in another place. Both of these vibhaktis are allowed for words that are used in the meaning of vina. Vina इत्यस्मिन् अर्थे ये केऽपि शब्दाः सन्ति तेषां योगे द्वितीया विभक्ति नो चेत् तृतीया विभक्ति. अस्मात् नियमात् अंतरेण इति शब्दस्य विषये अपि उभयथा प्रयोगः संभवति. द्वितीया विभक्ति अपि तृतीया विभक्तिः अपि
इति स्पष्टमस्ति, परन्तु इदं वाक्यम्, अयं नियमः, अयं सिद्धान्तः मुग्धबोधव्याकरणे वर्तते। पाणिनीयव्याकरणे तु अन्तरा अन्तरेण युक्ते इति सूत्रे स्पष्टरूपेण द्वितीया विभक्तिः एव उक्ता अस्ति। So this is a minor difference between the grammars. Mugdha Bodha Vyakarana allows a tritiya for antarena, that is Shambhuna antarena, becomes a valid prayoga. Paniniya Vyakarane tu tatra dvitiya vibhaktihi eva ukta drishyate. अनेन प्रकारेण अस्मिन् पाठे अन्तरा, अन्तरे तथा च अन्तरेण इति त्रयाणाम् अपि शब्दानां कश्चन ऊहः कृतः अस्ति। अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 24,200 पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 43,200 पाठः अस्तम् इति गतिसंज्ञकशब्दस्य विषये किञ्चित् विवृणोति। तत्र किं नाम गतिः? Most of you already know, but let's have a quick revision. प्रथमाध्यायस्य चतुर्थे पादे प्रादयः उपसर्गाः क्रियायोगे गतेश्च इति कश्चन अधिकारः वर्तते। अनेन अधिकारेण विशिष्टानां शब्दानां विशिष्टेषु सन्दर्भेषु गतिः इति व्याकरणविशिष्टा संज्ञा दत्ता अस्ति। उपसर्गसदृशाः एव केचन शब्दाः परन्तु उपसर्गसंज्ञकाः न सन्ति, तादृशम् एव तेषां प्रयोगः भवति। अतः उपसर्गभिन्नाः केचन शब्दाः भाषायाम् उपसर्गसदृशम् एव इत्युक्ते धातोः प्राक् प्रयुक्ताः दृश्यन्ते, एतेषां गतिः इति संज्ञा दत्ता वर्तते। तत्र गतिश्च उर्यादिच्युडाचश्च इत्यस्मिन् सर्वस्मिन् प्रकरणे ते प्राग् धातोः इति सूत्रपर्यन्तं सर्वे गतिसंज्ञकाः निर्दिष्टाः सन्ति। एतेषाम् उदाहरणानि कानि? नमस्करोति इत्यत्र नमस् इत्यस्य गतिसंज्ञा अस्ति। अलङ्करोति, अलम् इत्यस्य गतिसंज्ञा अस्ति। तिरो भवति, तिरस् इत्यस्य गतिसंज्ञा अस्ति। अनेन प्रकारेण भिन्नैः सूत्रैः भिन्नानां शब्दानां विशिष्टे सन्दर्भे गतिसंज्ञा विधीयते। तत्रैव विद्यमानम् अपरं सूत्रम् अस्तञ्च। अस्तञ्च इति सूत्रेण अस्तम् इति मकारान्तम् अव्ययं गतिसंज्ञकं भवति। सो अस्तम् इति अस्तशब्दस्य विभक्तिरूपम् अपि अस्ति, परन्तु तद् भिन्नम्। अस्तम् इति किञ्चन मकारान्तम् अव्ययम् अस्तं च इत्यनेन गतिसंज्ञकं भवति। अस्य गतिसंज्ञकस्य शब्दस्य सामान्यरूपेण प्रयोगः गमधातोः प्राक् कृतः दृश्यते। अस्तं गच्छति, अस्तं गतः, अस्तं गतिः इति अस्य उदाहरणानि। अस्य शब्दस्य निर्देशः अमरकोशे अपि कृतः अस्ति। सनानित्ये बहिर्बाह्ये स्म अतीते अस्तम अदर्शने। अव्ययवर्गे एव इयं पङ्क्तिः वर्तते। सो अस्तम् इति अव्ययस्य अदर्शनम् इति अर्थः अस्ति। सो अस्तं गच्छति इत्युक्ते अदृश्यः भवति इति आशयः। So in this line, he basically lists a few avyayas and their meanings. Sana is used in the meaning of nitya. Bahis is used in the meaning of bahya. Sma is used in the meaning of atita. And astam is used in the meaning of adarshana. Ataha atraiva astam iti shabdasya nirdeshat अस्तं इति मकारान्तं अव्ययम् अस्ति इति ज्ञायते।
इति निर्देशः माधवीयधातुवृत्तौ अपि अस्ति। अतः अस्त इति अकारान्त नपुंसकलिंग पुल्लिंगस्य वा द्वितीया एकवचनम् इति भिन्नम्। अत्र अस्तम् इति अव्ययसंज्ञकं गतिसंज्ञकं च पदं वर्तते। गतिसंज्ञकशब्दानां विषये किञ्चित् अधिकं जानीमः। गतिसंज्ञकशब्दानाम् उपस्थितौ क्त्वा प्रत्ययस्य ल्यप् आदेशः भवति। तत्र समासे अनय पूर्वे क्त्वो ल्यप गतिशब्दैः सह अपि समासः क्रियते कुगतिप्रादयः इति सूत्रम्। अतः गतिसंज्ञकशब्दानाम् उपस्थितौ समासे जाते क्त्वा प्रत्ययस्य ल्यप् आदेशः भवति। अस्तं प्लस गम प्लस क्त्वा, त्वा becomes ल्यप, अस्तङ्गत्य अनेन प्रकारेण अत्र तुगागमे कृते रूपं सिद्ध्यति। सो मकार गोes away, ह्रस्वस्य पिति कृति तुक causes तुगागम, अस्तङ्गत्य इति रूपं भवति। गतिसंज्ञकशब्दानां पदसंज्ञा अपि अस्ति। So not many people know this, but the words that are gatisamnyaka are first called as nipata. प्राग्रीश्वराः निपाताः इति सूत्रेण एतेषां निपातसंज्ञा भवति। निपातसंज्ञायां सत्यां स्वराद् निपातम् अव्ययम् इत्यनेन एतेषाम् अव्ययसंज्ञा भवति। अव्ययस्य अर्थवत्वात् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकत्वम् अस्ति। प्रातिपदिकात् पदनिर्माणार्थं सुप्रत्ययः विधीयते। अव्ययात् विहितस्य सुप्रत्ययस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। प्रत्ययस्य लोपे कृते अपि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययस्य लक्षणम् इत्युक्ते सुप्तिङन्तं पदम् इत्यनेन प्राप्तं पदत्वम् अव्ययस्य विषये अवश्यं विधीयते। अतः अस्तङ्गच्छति इत्यस्मिन् उदाहरणे वस्तुतः तत्र पदद्वयं वर्तते। सो जस्ट लाइक रामः गच्छति इत्यत्र पदद्वयमस्ति, अनेनैव प्रकारेण अस्तङ्गच्छति इत्यत्रापि पदद्वयं वर्तते। परन्तु तत्र कः विशेषः? एतयोः द्वयोः पदयोः मध्ये तृतीयं पदं नैव प्रवेष्टुम् अर्हति। द सूत्रं ते प्राग् धातोः that occurs in the section of the gati samnya tells us that the gati samnyaka words must appear immediately before the corresponding dhatu. अतः यद्यपि अत्र पदद्वयं वर्तते तथापि तयोः मध्ये तृतीयं पदं नैव प्रवेष्टुम् अर्हति। अतश्च अस्तं सूर्यः गच्छति इति अनुचितमस्ति। सूर्यः अस्तं गच्छति इत्येव वक्तव्यम्। Astam and Gacchati must be in the same order, even though Astam has a separate Gati Samnya. Agre gacchamaha. तत्र अस्तं इति गतिसंज्ञकस्य शब्दस्य विशिष्टेषु वाक्येषु उदाहरणानि पश्यामः। उदेति सविता रक्तः रक्तश्चास्तमये तथा। उदये अपि पाठभेदः अस्ति। उदये सविता रक्तः रक्तश्चास्तमये तथा इत्यत्र अस्तमय इति शब्दः अस्ति। अस्तं प्लस अय. So this looks like mayat pratyaya or something, but it is not like that. It is astam plus aya. अत्रापि अस्तं इति गतिसंज्ञकः शब्दः अस्ति। इण इति धातुः, तस्मात् भावे अच् प्रत्ययः कृत्यल्लिटो बहुलम् इत्यनेन भावे अच् प्रत्यये कृते अस्तं E plus ach becomes aya, astam plus aya, astamaya gamana kriya. भावः अस्ति, इण धातोः भावः अस्ति, इण गतौ इत्यस्य भावः गमनम्, अतः अस्तङ्गमनम् इति अत्र आशयः। If we incorrectly use the asta as the akaranta word, astam, aste, astani, or astah, astau, astaha, that asta word if you end up using over here, tarhi astamaya iti rupam naiva bhavet. यदि तत्र व्यस्त प्रयोगः अस्ति, समासः न करणीयः, तर्हि अस्तस्य अयः. So इण plus ach will become aya
and then astasya aya, the going or coming of the disappearance. Astasya aya समस्त प्रयोगे अस्त plus aya savarna dirgham krutva astaya. So this looks like chaturthi ekvachanam. This is not chaturthi ekvachanam. Asta plus aya astaya. केवलं तत्र सवर्णदीर्घः अस्ति. अस्त इति पूर्वपदम्, अय इति उत्तरपदम्, अस्ताय इति समस्तपदम्. विषयः कः? समस्तपदे अस्ताय, व्यस्तप्रयोगे अस्तस्य अय. परन्तु अस्तमय इति शब्दः यदि कथञ्चित् साधनीयः तर्हि तत्र अस्तम् इति मकारान्तम् अव्ययं स्वीकर्तव्यम्. अन्यदपि उदाहरणं तिरोधानं च यत्रैति तदेवास्तमनं रवेः. ज्योतिषशास्त्रे अयं निर्देशः दृश्यते. अस्तमन इत्यत्रापि अस्तम प्लस अन भावे अपप्रत्ययः अस्ति. अन इति धातुः, अस्तम इति गतिसंज्ञकः शब्दः, अस्तमन इति रूपं. पुनरेकवारम् अस्तङ्गमनम् इत्येव अर्थः. तृतीयमुदाहरणं रघुवंशात् स्वीकृतमस्ति. राज्यम् अस्तमितेश्वरम्. अत्र तु स्पष्टरूपेण अस्तम् इति शब्दः एव प्रयुक्तः अस्ति. राज्यम् अस्तम् इतेश्वरम् इति तिरोधानं गतः इति अस्य अर्थः. एकम् उदाहरणं यत्र अस्त इति अकारान्तः शब्दः अस्तगमन इत्यत्र प्रयुक्तः दृश्यते. So astagmana, you don't hear a makara. That makara which is a part of the avyaya will not go anywhere. It is not a vibhakti pratyaya that will undergo a lopa. So if you don't hear a makara, it means that it is not astam word, but it is akaranta word asta. So astagmana iti shabde astam iti makarantam avyayam nasti. अत्र अस्त इति अकारान्त पुल्लिंग शब्दः षष्ठी तत्पुरुष समासे विद्यते. अस्तस्य गमनम् अस्तगमनम् इति अत्र रूपं भवति. अतः एतेषु सर्वेषु उदाहरणेषु उभयथा अस्माभिः दृष्टम्. आदिस्थेषु त्रिषु उदाहरणेषु अस्तम् इति मकारान्तम् अव्ययं कथं प्रयुक्तमस्ति तद्दृष्टम्. अन्तिमे उदाहरणे अस्त इति अकारान्त पुल्लिङ्गः शब्दः कथं प्रयुज्यते तदपि दृष्टम्. अनेन प्रकारेण अत्र अस्मिन् पाठे गतिसंज्ञकस्य अस्तम् इति शब्दस्य विवरणं दत्तमस्ति. अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 43-200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 44-200तमः पाठः सुभ्रू दीर्घ उकारः सुभ्रू इति शब्दस्य सुभ्रू ह्रस्व उकारः इति रूपं कथं सिद्ध्यति तस्मिन् सन्दर्भे किञ्चित् विवृणोति. तत्र सुभ्रू इति दीर्घ उकारान्त स्त्रीलिङ्गः शब्दः. So the original pratipadikam is subhru. The form that we want to talk about is subhru, hrasva ghatita form. So subhru iti dirgha ukaranta strilingah shabdah shobhane bhruvau yasyaha sa, the one with beautiful eyebrows. शोभने भ्रुवौ यस्याः सा सुभ्रुः इति दीर्घ उकारान्त स्त्रीलिंग शब्दः सिद्ध्यति. किंचित् भ्रू इति शब्दस्य विषये आदौ पश्यामः. भ्रम इति धातोः भ्रमेश्च डूः इति उणादिसूत्रेण डू इति उणादि प्रत्ययः भवति. भ्रम प्लस डू प्रत्ययस्य डित्वात् टिलोपः
सो भ्र प्लस ऊ भ्रू इति शब्दः सिद्ध्यति. This is not a स्त्री pratyayanta word. We don't have a स्त्री pratyaya present over here. अतः बहुव्रीहि समासः यदा क्रियते शोभने भ्रुवौ यस्याः सा तत्र सुभ्रू इति प्रातिपदिकस्य यदा निर्माणं भवति तदा गोस्त्रियोरुपसर्जनस्य इति सूत्रेण तत्र ह्रस्वादेशः न भवति. If the original word is dirgha, then on doing the bahuvrihi samasa, the gostriorupasarjanasya sutram kicks in and it causes a hraswadesha. The typical textbook example for this is nishkaushambihi, the one that has been removed from the kaushambi. निष्क्रांता कौशाम्ब्याः इत्यत्र निष् प्लस कौशाम्बी इति बहुव्रीहि समासे कृते यद्यपि कौशाम्बी इति दीर्घघटितः शब्दः अस्ति तथापि तत्र स्त्री प्रत्ययः अस्ति. अतः गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वादेशः भवति. If the Uttarapadam of a Bahuvrihi Samasa is a Stri Pratyayanta entity, then there will be a Raswadesha. For example, Nishkaushambihi, Atimalaha, Pullingasya udaharanamasti, Atimalaha anena prakarena. परंतु अत्र किमस्ति शोभने भ्रुवौ यस्याः सा इत्यत्र सु इति पूर्वपदं भ्रू इति उत्तरपदम् इदम् उत्तरपदं स्त्री प्रत्ययान्तं नास्ति. डू इति उणादि प्रत्ययः अस्ति, स्त्री प्रत्ययः नास्ति. अतः अत्र सुभ्रू इति प्रातिपदिकस्य निर्माणसमये गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वादेशः न भवति. अन्यः विषयः भ्रू इति शब्दस्य यूस्त्र्याख्यौ नदी इत्यनेन नदी संज्ञा विधीयते, परन्तु अत्र नेयङ्वङ् स्थानावस्त्री इत्यनेन निषेधः अपि भवति. भ्रूः भ्रुवौ भ्रुवः, so you have that uwang particle coming over there, so नेयङ्वङ् स्थानावस्त्री इत्यनेन भ्रू इत्यस्य नदी संज्ञा निषिध्यते. Once there is no nadi samnya on bhru, you cannot have a nadi samnya magically appearing on subhru. So subhru ityasyapi nadi samnya na bhavati. Ataha, now this part is crucial. Ataha asya shabdasya sambodhana ekavachane ambarthanadyorhaswaha ityanena hraswadeshaha na bhavati. Ambarthanadyorhaswaha will cause a hraswadesha for nadi samyaka words. He nadi, हे घटी, हे देवी. सो नदी संज्ञक शब्दानां विषये संबोधन एकवचने ह्रस्वादेशः भवति, परन्तु तादृशः ह्रस्वादेशः अत्र सुभ्रू शब्दस्य विषये न भवति. एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सुप्रत्ययस्य लोपः अपि न भवति, बिकॉज़ वी सॉ देयर इज नो ह्रस्व ओवर हियर. अतः सुभ्रू इति शब्दस्य संबोधनस्य एकवचनं सुभ्रूः इति एव विद्यते. This is the crucial point. For nadi it is he nadi, for say devi it is he devi, for subhru it is subhruhu. You do not get a hraswadesha, you do not get a supratyaya lopa. The form is subhruhu as it is. That has been explained in Balamanorama. भ्रमेश्च डूः इति डू प्रत्ययान्तः अयं शब्दः अचिष्णु धातु भ्रुवाम इति उवंग इत्यादि विशेषस्तु सुगमः. एवरीबडी नोज दिस बाय नाउ. सो सु इत्युक्ते शोभना भ्रूः यस्याः सा सुभ्रूः इति सुभ्रूः इति शब्दः भवति. अस्त्री प्रत्ययान्तत्वात् गोस्त्रियोरुपसर्जनस्य इति ह्रस्वादेशः न भवति. नेयङ्वङ् स्थानावस्त्री इति भ्रूशब्दस्य तदन्तस्य च
निषेधात् नदी संज्ञा अपि न भवति. So ह्रस्वादेश is blocked, नदी संज्ञा is blocked. ततश्च अम्बार्थनद्योर्ह्रस्वः इति नदी कार्यम् अपि न भवति. अतः हे सुभ्रूः इति एव संबोधनस्य एकवचनं विधीयते. Having said that, in Bhattikavya, he uses the Hraswa Ghatita form called Subhru as a Sambodhana Ekvachana. That's basically the title of the slide. Instead of using Subhruhu, he ends up in using Subhru as the Hraswa Ghatita form. Ha pitaha क्वासि हे सुभ्रु इति प्रयोगः भट्टिकाव्ये दृश्यते. कथम् एतादृशः प्रयोगः इति तत्र सिद्धान्तकौमुद्याम् अस्मिन्नेव सूत्रे प्रश्नः कृतः अस्ति. किञ्च तत्र प्रमादः एव अयम्. This is a mistake. We should not be using ह्रस्व घटित form over here. सुभ्रू इति रूपम् उचितं नास्ति. सुभ्रू इति शब्दस्य संबोधनस्य एकवचनं सुभ्रूः इति एव भवति. हा पितः क्वासि हे सुभ्रू इत्यत्र विद्यमानं सुभ्रू इति प्रयोगः प्रमादः एव अयम् इति बहूनां वैयाकरणानां मतम् इति अत्र सिद्धान्तकौमुद्यां स्पष्टीकृतमस्ति. Having said that, when many people make a mistake like this, when you see the Hraswa Ghatita Subhru form at multiple places employed by scholars like, say, for example, Kalidasa or say Bhatti, then the typical tendency of the grammarians, as all of you know by now, is to somehow justify that prayoga. स्थितस्य गतिः चिन्तनीया, नो चेत् प्रयोगशरणाः वैयाकरणाः. अतः सुभ्रु इति शब्दस्य सुभ्रु इत्येव संबोधनैकवचनं बहुत्रं प्रयुक्तं दृष्ट्वा वैयाकरणैः कथञ्चित् तस्य समाधानं क्रियते. सो कुमारसम्भवे अस्ति विमानिता सुभ्रुपितुर्गृहे गतः. रामायणे अस्ति किं नृत्कारणं सुभ्रुप्रकृत्या मृदुमानसः. नारदपुराणे अस्ति कृतं वचः सुभ्रुसमीहितं ते. So you have multiple such occurrences of this subhru, and you cannot say pramadaha, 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 and so on. I mean, you might be able to say that, but a better approach would be to somehow stretch the sutras, use your imagination, and kathanchit tasya samarthanam karaniyam. So that is the gist of this lesson. We are going to see 3 different tricks with which the word subhru can be justified. Again, before we start the discussion, understand this is hand waving. These are tricks. These are pulling up things from the sleeves. There will be loopholes. There will be mistakes. There will be things that are difficult to accept. परन्तु कथञ्चित् समाधानं करणीयम् इति अस्ति. तत्र प्रथमं स्पष्टीकरणं कुमारसम्भवे सुभ्रु इति शब्दः अस्ति. तत्र मल्लिनाथेन अयं निर्देशः कृतः अस्ति. इदं स्पष्टीकरणं मल्लिनाथेन दत्तं वर्तते. अप्राणिजातेश्चारज्वादीनाम् इत्यत्र अलाबूः कर्कन्धूः इति ऊकारान्तादपि ऊङ् प्रत्ययम् उदाजहार भाष्यकारः. एतस्मादेव ज्ञापकात् क्वचित् उकारन्तस्यापि ऊङ्गन्तत्वात् नदीत्वे ह्रस्वत्वम्. Slightly complex, actually quite complex, but let's go slow and understand this. I will first explain and then we will read the description. Atra subhru, the original pratipadikam subhru, ityasya vishaye subhru iti ह्रस्वादेशः सम्बुद्धौ कथं न भवति इति अस्माभिः पूर्वं दृष्टं. तत्र नदी संज्ञा एव नास्ति.
इति तत्र उच्यते। इदानीं मल्लिनाथेन किमुक्तमस्ति? The original word Subhru actually has a Nadi Samnya. Because it has a Nadi Samnya, a Raswa is possible. So the very base itself is changed by Mallinatha. He says Subhru has a Nadi Samnya. Now, how does Subhru has a Nadi Samnya? He says Subhru इत्यत्र वस्तुतः कश्चन स्त्री प्रत्ययः अस्ति. So as soon as there is a स्त्री pratyaya present over there, you Striakhyo Nadi can create a Nadi Samnya over there. So Subhru ityatra vastutah kaschana स्त्री pratyayah asti. So he says there is a sutram called Ungutaha. This sutram gives a स्त्री pratyaya called Ung. This Ung Stri Pratyaya is actually present inside Subhru. So according to Mallinatha, the word Subhru is actually created using two Pratyayas. Let's go on the previous slide. Obviously, there will be the Do Pratyaya over there. In addition to that, there is Ung Pratyaya over there. So understand this. This is crucial. What he says is that you have the original Subhru word, which is Dirgha Ukaranta, and Ung Pratyaya is added on the top of it. So Dirgha Ukara plus Dirgha Ukara, Savarna Dirgha gives you Dirgha Ukara. So anyway, there is no difference in the form. But the Subhru word now is Ung Pratyayanta word. Once there is an Ung Pratyaya, use Striakhyo Nadi will cause a Nadi Samnya. There won't be Niyang Vang Sthana Vastri applied over there. Therefore, Nadi Samnya remains unaltered, abadhita, and once Nadi Samnya is there, Raswadesha can very easily be justified. Now the question over here is, how do we justify that Dirgha Ung Pratyaya on the Dirgha Ukaranta word? Because the Unguta Sutram gives the Ung Pratyaya on the Rasva Ukaranta word. Ungutaha iti sutrena Ung iti pratyayah Rasva Ukarantat uchyate. तर्हि तत्र दीर्घ उकारान्तात् ऊङ् प्रत्ययः कथं भवति? So that's where little bit trick playing business comes in. What Mallinatha says is that there is a Vartikam in this particular sutram called Aprani Jatesha Arajvadinam. The meaning of this Vartikam is not needed. What is required is that while explaining this Vartika, Bhashyakara has quoted two words. He has quoted Alabuhu and he has quoted Karkandhuhu. These are basically names of some vegetable plants, bottle gourd and so on. So Alabuhu and Karkandhuhu, Mallinatha asks us to pay attention on these words. Other things are out of context, out of scope. We don't need the meaning of Aprani Jatescha Rajwadinam and so on. Only focus on Alabuhu and Karkandhuhu. What Mallinatha says over here is that Alabuhu word is actually Alabu, Dirgha Ukara plus Ung. Similarly, Karkandhuhu is actually Karkandhu plus Ung. So in both these examples, Dirgha Ukara was there in the Pratipadika and an additional Ung Pratyaya has been added. Therefore, even though there is no particular sutram which will allow Ung Pratyaya on Dirgha Ukaranta words, still examples like Alabu and Karkandhu, they somehow indicate that such a configuration is possible. So Ungutaha ityatra bhashykarena
अप्राणिजातेश्च अरज्वादीनाम् इत्यस्य वार्तिकस्य व्याख्यानसमये अलाबुः कर्कन्धुः इति शब्दौ उक्तौ स्तः. These are dirgha ukaranta words. They are generated from again dirgha ukaranta words. So dirgha ukaranta shabdat ung pratyaye krute. Alabu plus ung becomes alabu. Karkandhu plus ung becomes karkandhu. Now, these two examples clearly indicate that ukaranta shabdat api sutram nasti chedapi ung bhavati. Ataha subhru plus ung becomes subhru. Who stops us from adding an ung? So if you add an ung, now there won't be uangadesha. Achishnu dhatu bhruvam is not applicable. Nadi samnya is there. Hraswadesha is now not an issue. The problem with this argument, we are already doing too much complex things, but still one last bit. The problem with this argument is that in case of examples like Alabu and Karkandhu, where ung was added on an already dirgha word, Alabuhu Karkandhu ityatra ukarantat ung pratyasya vidhanam swara karyasya krute asti. So in the Swara Prakaranam, there is a specific karya. We do not need to go in the details, but there is some specific karya present in the Swara Prakaranam that requires ung pratyaya on alabu and karkandhu. Therefore, Bhashyakara has added the ung pratyaya over there. This kind of examples, alabuhu and karkandhuhu, cannot be taken as a general license for adding ung pratyaya wherever we want, because ung pratyaya in alabu and karkandhu has a particular prayojan related to the swara karya. Etadrusham swara karyam subhru shabdasya vishe na avashyakam. Whatever swara karya forced the ung on alabu or ung on karkandhu, that swara karya is not applicable for subhru. Therefore, it is hard to justify the ung on subhru. अतः तत्र यद्यपि मल्लिनाथेन कथंचित् इदं स्पष्टीकृतम् अस्ति, तथापि तत्र कश्चन आक्षेपः पंडितैः स्वीक्रियते. So this is the first solution. कुमार संभवस्य व्याख्याने अलाबुहु कर्कंदुहु इति ऊकारान्ताद् अपि ऊङ् प्रत्ययम् उदाजहार भाष्यकारः एतस्मादेव ज्ञापकात् क्वचित् ऊकारन्तस्य अपि उङ्गन्तत्वात् नदीत्वे ह्रस्वत्वम् इति आशयः. There are two more explanations. The second explanation given by Sharanadeva in Durghata Vritti, he says, Vami ityataha vagranam apakrishya vyabhastita vibhasha bhavitum arhati. So this is actually a simple explanation. What he says is that you have a set of sutras, Neyangvang, Sthana, Vastri and Vami. This Vami has Va in it. You pull it in the previous sutram. So it actually becomes Va na iyangvang sthanavastri, which would mean iyang sthani tatha uvang sthani yah shabdah tatra vikalpena kutrachit nadi samya bhavitum arhati. So neyangvang sthanavastri was an outright nishedha. You do an apakarsha, reverse pulling of Va from the next sutram. So it becomes a vibhasha, and take it as a vyavasthita vibhasha, which means vyakhyanam drishtva tadrisham vibhasha karyam bhavati. Ataha vami iti uttara sutre vidyamanaha va iti shabdaha apakarsha rupena pull reverse in neyangvang sthanavastri, take it as a vyavasthita vibhasha, which means subhru iti shabdasya vishaye eva nadi samya vikalpena bhavati. Once nadi samya is there, ambartha nadyo hrasvaha and so on, iti subhru iti rupam api avashyam siddhyati. So that is the explanation
actually given by some grammarian called Shrikantha and quoted by Sharanadeva in Durghatavritti. Vami ityatah vagrhanam apakrusha vyavasthita vibhashatvat tatra kathanchit nadi samnya bhavitum arhati. The problem with this particular explanation is that this cannot be considered as a valid answer, because if Panini really wanted a Vyavasthita Vibhasha over here, he could have himself said Va Iyanguvang Sthanavastri. So there was no reason to say Na Iyanguvang Sthanavastri and Vami. So explicit negation and then Vikalpa, this itself tells that Panini does not want a Vibhasha in Neyanguvang Sthanavastri. Otherwise, he would have said Va Iyanguvang Sthanavastri. So this is actually again a weak argument. Iyam durbala yuktihi Panini yadi etadrusham aishishya tarhi saha swayameva va iyanguvang sthanavastri iti sutram vyarachayishat. So again, second argument, people have objection on it. The third argument is even simpler and even weird. Samanye napumsakam iti nyayah asti. Samanye napumsaka means that all words in the language can be used in napumsaka. There is a very weird nyaya. It has been explained in Striyam also, how the gender of objects is defined. It is because of interaction between the sattva, raja and tama qualities inside an object and so on. And then there is some siddhanta put forth by some stream of Vaiyakarnas which says a samanya napumsakam, every word irrespective of what is its linga can be used in napumsakalinga. If you accept that nyaya, there is a detailed argument on this in 413 Striyam Balamanorama, if anybody wants to know more, or I think 4 Ajadyatashtab, one of them. So samanye napumsakam iti nyayam svikurmaschet. Subhru Shabda can be considered Napumsaka. So even though it is a Strilinga, take it as a Napumsakalinga. Once it becomes Napumsakalinga, all problems are solved. Madhu ityasya Napumsakalinge Madhu ityeva ekvachanam bhavati. अतः ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन प्रातिपदिकस्य ह्रस्वादेशः स्वमोर् नपुंसकात् इत्यनेन सुप्रत्ययस्य लोपे कृते सुभ्रू इति रूपं सिद्ध्यति. This last part is typing mistake. अनेन प्रकारेण सामान्य नपुंसकम इति उक्त्वा कथंचित स्पष्टीकरणं दीयते. So again, this is hand waving. Samanya napumsaka nyaya itself may not be acceptable by many people. So eteshu kimapi samadhanam svikriyate chet tatra akshepah asti eva. Tathapi prayoga bahulyam drushtva. If many people have used such a prayoga, we are forced to give some kind of explanation. So prayoga bahulyam drushtva kathanchit samarthanam datavyam iti hetuna etani samadhanani vaiyakarnaihi pratipaditani vartante ayam atra asya pathasya nirnayah asti. अत्रैव भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 44,200तमः पाठः समाप्तः.